यज्ञभागविदामहे प्रतिक्रियतां गन्धोद्यामदगन्धमतमद व्यापस्त कुम्भतो कागां कैलासाचलविग्रहायमवलं पौरोम्यतां ओम आं क्रमे इंद्र दिक्पालक देवाय दिवत्र आगच्छ आगच्छ तिष्ठ तिष्ठारडत्र मम सन्निधो भोगोटुडु स्वाहा। ओम आं क्रमे इंद्र दिक्पालक देवाय दिवत्यं पाद्यं गन्धवर्चनं पुष्पं दीपं धूपं इदं सर्वं बलिं फलवत्सवाभरणं ताम्बूलं सुचीकं यज्ञभागविदामहे प्रतिक्रियतां प्रतिक्रियताम् इति स्वाहा। प्रवन्नं किङ्कणीलग्नभृङ्गं प्रगतोरणममूढं लोककीलापसंसं हरणमणिविभूषाभूषितं सत्यसंसं त्रतमलिनसहितं स्वाद्वयां व्यासवामि। ओम आं क्रमे अग्निदिक्पालकदेवाय मम सन्निधो भवतु स्वाहा। ओम आं क्रमे अग्निदिक्पालकदेवाधिपत्यं पाद्यं गन्धवचनं पुष्पं दीपं धूपम् इदं सर्वं बलिं फलमसमापणं ताम्बूलं सत्यैकमित्यभागविधामहे प्रतिक्रियतां प्रतिक्रियताम् इति स्वाहा। नीलाञ्चन बलसमाय गूढं लोहरूप महाशङ्को वैरवंश विनाशकः शिखरे त्वं निषीदात्र महाभक्तासितो भव। ओम लिङ्गे शम्भो आगच्छागच्छ तिष्ठ तिष्ठ सन्निहितो भवतु। அடுத்து சங்கார்ச்சனம் அந்த புஷ்பம் अनेकान्त मनोद्योत प्रचण्डोत दिवामणिः एवं विधत्तं शम्भो ॐ ह्रीं शङ्कोच्चनं करोमि। वरुणमनमेष्यमात्मा। ओम आं क्रमे वरुण दिक्पालक देवात्र आगच्छ आगच्छ अत्र तिष्ठ अत्र मम सन्निधो भवतु स्वाहा। ओम आं क्रमे वरुण दिक्पालक देवाधिपत्यं पाद्यं गन्धवक्षदं पुष्पं दीपं धूपम् इदं सर्वं बलिं फलवसमापणं ताम्बूलं सुचीकं यज्ञभागविदामहे प्रतिक्रियतां प्रतिक्रियताम् इति स्वाहा। सद्धर्मकुम्भघटितस्य सुकुम्भस्य धाम्ना धाम्ना सुदीर्घ देवादिदेव भवने प्रथमं सुकुम्भं भद्रे दिनामकं विनिवेशयामि। ॐ ह्रीं नमो सिद्धां प्रथमस्थाने भद्रकुम्भस्थापनं करोमि। मम सन्निधो भवतु स्वाहा। ओम आं क्रमे वरुण दिक्पालक देवाधिपत्यं पाद्यं गन्धवक्षदं पुष्पं दीपं धूपं भद्रकुम्भस्थापनं करोमि। ताम्बूलं सुचीकं அடுத்து प्रतिक्रियतां प्रतिक्रिया देवमयीं भद्रकुम्भं पूजये विदितोन्महं दिनमन्दिरमोक्षस्थां परिपूर्तिं प्रसूचिकाम्। ॐ ह्रीं भद्रकुम्भ पूजनं करोमि। राजराज विकासये जनराज கை வச்சுங்க அந்த மஞ்சள். ओम आं क्रमे वायु दिक्पालक देवाधिपत्य आगच्छ आगच्छ अत्र तिष्ठति। स्थाल्यामुपरि मे भागे सच्चामीकरचक्रिकां स्थापयेकं विशेषेण मुखे च कलशोत्सवे। ॐ ह्रीं नमो सर्वसिद्धानं सिद्धचक्राधिपति द्वितीयस्थाने भद्रकुम्भपीठे चक्रिका स्थापनं चक्रिका। कुबेर कुबेर छत्रचन्द्रकलापितं चक्रिका स्थापनं करोमि। चक्रिकां ते समर्पयामि धर्मचक्र समन्वितं पूजये कलशोद्धारे दिनमन्दिररक्षका। ॐ ह्रीं भद्रकुम्भकलशपीठे चक्रिका पूजनं करोमि। அந்த இடத்துல மஞ்சள் அரிசி. ईशान्य दिक्पालक देवाधिपत्य आगच्छ आगच्छ अत्र तिष्ठ तिष्ठारडत्र मम எங்க கை தொடுறீங்களோ அங்க. ओम आं क्रमे हेमपद्मस्थितं देव करोमि हेमपद्मवत् दिनमन्दिरमूर्धस्थं स्थिरं तिष्ठ दिवानिशम्। ॐ ह्रीं नमो सिद्धां सिद्धचक्राधिपति तृतीयस्थाने हेमपद्मकुम्भस्थापनम्। आरोग्य केसरिगतो रमणोरबन्धं ग्रन्थं तदा हेमकुम्भस्थापनं करोमि अहम्। रोगिणीयुवतवल्लमाह्वयामि तस्यामरेन्द्र वरुणकरदस्य। हे அப்புறம் மஞ்சள் அரிசி. हेमपद्मनिभं हेम पद्मकुम्भं समर्चये प्रतिष्ठाय विधो नित्यं जलगन्धाक्षतानि। ॐ ह्रीं हेमपद्मकुम्भार्चनं करोमि। அதில் மஞ்சள் அரிசி எல்லாம் ஒரு அரிசி எல்லாம். स्थाल्यामुपरि मे भागे सच्चामि करचक्रिकां चिरं तिष्ठतु शोभा च करिभूतां जनामूर्तिनाम्। ॐ ह्रीं नमो सिद्धानं सिद्धचक्र चतुर्थस्थाने हेमपद्मकुम्भपीठे कनकचक्रिका स्थापनं। आरूढदिद्रदगदधरणेन्द्रपीठे ओम आं அதுக்கு இப்போ புஷ்பாஞ்சலி. चक्रिका पूजनं कुर्वे भृङ्गरक्षार्थमेव च जलगन्धादिभिः सम्यक् शान्त्यर्थं कलशोत्सवे ॐ कनकचक्रिका पूजनं करोमि इति स्वाहा। पुष्पं दीपं। அதுக்கப்புறம் மேல ஹேமகும்ப மகேஸ்தாலயம் சக்ரிகோபரே சுஸ்திரா சிரம் ஜெயதி சாம்ராஜ்யம் பதவி பிரசாதித. ஓம் பிரணவா சித்தானம் புத்த சக்கராதிபதி பஞ்சமஸ்தானே ஹேமகும்பஸ்தாபனம் கரோமி ஸ்வாஹா. ஹேமகும்ப மகேஸ்தாலிம் பூஜையே விதிகோ மதா நிரமந்திர.